कर्पूरगौरव करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे हरिन्द्रे भवं भवानी सहितं नमामि माला कलितालकाय कपालमालं वितसुन्दराय दिव्याम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय भालिन्दुटाङ्गनवन्दीनचरण टोळ्यानि पाहि तुझे प्रेमे आली गण आनन्दे पूजन भावे उवा त्वमेव माता पिता त्वमेव त्वमेव बन्धु सखा त्वमेव त्वमेव विद्या विद्याद्रोणं त्वमेव त्वमेव सर्वं मम देव देवदेव कायेन वाचा मनसेन्द्रियर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावत् करोमि यज्ञं सकलं परस्मै नारायणा इति समर्पयामि अच्युतं केश्वं रामनारायणं कृष्णदामोदरं वासुदेवं हरि श्रीधरं माधवं गोपिका